श्रीहरिः श्रीविष्णुसहस्रनामस्तोत्रम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ओं श्रीपरमात्मने नमः। अथ श्रीविष्णुसहस्रनामस्तोत्रम्। ओं विश्वं विष्णुरष्टकारो भूतभव्यो भवत्प्रभुः भूतकृद्भूतरुद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी चतुर्घ्नोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहोऽपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभुः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महासुनः अनादिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्तुष्टः स्थाविष्टः स्थाविरो ध्रुवः अग्राह्यः शचुतः कृष्णो लोहिताक्षः प्रतद्दनः प्रभूतात्रिकुब्धामा पवित्रं मङ्गलं परम् ईशानः प्रणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतघ्नः कुतरात्मवान् सुरेशः शरणं शर्म श्रुताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकप्रमे आत्मा सर्वयोगविनिस्तृतः वस्त्रसमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो ऋषकर्मा ऋषाकृतिः रुद्रो भविष्युरा बभुर्विश्वनिः शुचिश्रावः अमृतः शाश्वतः तणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुविश्वक्सेनो जनार्दनः वेदो वेदविद्व्यांगो वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृतः चतुरात्मा चतुर्युवः चतुर्दष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सैष्णो जगदादिजः अनघो विजयो जेता विषयोनिः पुनरसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः अतीन्द्रः संग्रह सर्गोधुतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशोपः श्रीमान् मे आत्मा महादृधृ महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दां पतिः मरीचिर्दमनो हंसः सुपर्णो भजवोत्तमः हिरण्यनाभः तपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्मषणः शास्ता विष्णुतात्मा सुरार्यः गुरुर्गुरोत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः तृग्वी वाचस्पितृदारधीः अग्रणिर्ग्रामणीः श्रीमन्यायो नेता समीरणः सहस्रमूर्ध्रा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वही नरनिनो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृगुषु भुगुभुः सत्कर्ता सत्कृतः साधुर्जुः नारायणरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृचुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः ऋषाहि ऋषभो विष्णुषपर्वा ऋषोदरः वर्धनोर्धमानश्च वियुक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो सुदोसुः नैकरूपो बृहद्रूपः शुपृष्टः प्रकाशनः ओजस्तेजोधरः प्रकाशात्मा प्रतापनः वृद्धः स्पष्टाक्षरो मन्त्रचन्दनं शुर्भास्कराद्युतिः अमृतांशोद्भवो भानुः शाबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजेत् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वभावमहीधरः अच्युतः प्रथितः प्राणः प्रणदो वासवानुजः अपां निद्राधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो रदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः
अनुकूलः चितावर्तः पद्मी पद्मनभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्धोर्धात्मा महक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवास्तमित्युञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवान्मिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः कर्णं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो स्थानः संस्थानः स्थानदो ध्रुवः परधीः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षुणः रामो विरामो विरजो मार्गो नयो नयोन्नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्रणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वार्धोक्षजः ऋतुः दर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामोऽंश दक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमोऽयम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थाविष्टो भूर्धर्मविपो महामकः नक्षत्रनेमिर्नक्षत्री क्षमः क्षमः सनीहनः यज्ञैज्यो महेज्यश्च क्रतुः सतरं सतां गतिः सर्वदर्शीमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुहृतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुरुदारणः स्वापनः स्वावशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सरो वत्सी रत्नगर्भो धनेश्वरः धर्मगुद्धर्मी सदशत्क्षरं क्षरम् अविज्ञाता सत्रांशुर्धाता कृतलक्षणः गहस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूत्भोक्ता कपीन्द्रो भूर्दक्षिणः सोमपामृतपः सोमः पुरुत्पुरुषोत्तमः विनयो जयः सत्यसन्धो दशारिः सततां पतिः देवो विनेता साक्षी मुकुन्दो मितविक्रमः अम्भो निधृन्तात्मा महो दधिशोऽन्तकः अजो महार्हिः स्वाभायोचितमित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तक्रोत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदः स्वाङ्गोजितः कृष्णोरुढः सङ्कर्षणोच्युतः वर्णो वारणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः श्रेष्ठोर्गधत्तमः सुधन्वकण्डपरशुद्धारणो रणप्रदः दिव्सर्वदृग्व्यासो वाचस्पत्रयो निजः त्रिसामा सामगः सामानिर्वाणं भेषजं भीषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणं शुभाङ्गः शान्तिदः दृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षीमकृच्छुवः श्रीवत्सोक्षाः श्रीवासः श्रीपतिः श्रीमतां वरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षः शृङ्गः अच्युतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्नसंशयः उदीर्णः सर्वतचक्षुर्णेशः शाश्वतस्थिरः भूषयो भूषणो भूतृविशोकः शोकनाशनः अर्चिष्मान् ऋषितः कुम्भो शुद्धात्मा शोधनः अनिरुद्धो प्रत्यतः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देशोपरिविष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्मवर्धनः ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाकृतुर्महायज्वा महायज्ञो महाविः स्तव्यः स्तवप्रियः स्तोत्रं ततिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तनामयः मनोजवतीर्थकरो श्रयता वसुप्रदः वसुप्रदो वासुदेवो वसुरसमना हविः सद्गतिः सत्रुतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूता वासो वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पदो दृप्तो
दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकर्मूर्तिर्व्यक्तः शतमूर्तिः शताननः एको नैकः सवः कः किम् एतत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तोत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्द्राङ्गदी वीरः विषमः शून्यो घृतशिरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी लोकधृक् सुमेधा मेधजो धन्यः सत्यमेधा धराधरः तेजो ऋषोधरः सर्वक्षत्रभृतांवरः प्रग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहुश्चतुर्युवः चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जो दुर्त्रिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्म महकर्म कृतकर्म कृतागमः उद्भवः सुन्दरः सुन्दोरत्नाभः सुलोचनः अर्को वाजसनः शृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृताश्वामृतोपहो सर्वज्ञः सर्वतोमुखः सुलभः सुहृतः सिद्धः शत्रुजिच्छत्रुतापनः न्याग्रोधुम्बरो शत्थच्चणुरान्ध्रणिशूदनः सहस्रार्चिः सप्ताजूहः सप्तैदः सप्तवाहनः अमूर्तिरणघो चिन्त्यो भयकृद्भयनाशनः अणुबृहत्फृशः स्थूलो गुणनिर्गुणमहान् अधृतः सुधृतः स्वास्यः प्रग्वांशोंशोर्धनः भारवृत्खाथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसाहो नियन्ता नियमो यमः सत्त्वास्नात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हिः प्रियाकृत्प्रीतिवर्धनः विहासगतिर्ज्योतिः सुरुचुर्हृद्भुगुभुः रविविरोचनः सूर्यः सविता रविलोचनः अनन्तो हुत्भुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदा मुष्ये लोकाधिष्ठानमद्भुतः सनासनाततमः कपिलः कपिलप्रियः स्वस्तिदः स्वस्तिकृत्स्वस्ति स्वस्तिभुक्स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्रे विक्रम्योर्जितशासनः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वितभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः परिवर्तितः अनन्तरूपो अनन्तश्रीजितमनुर्भयापहः चतुरत्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भो लक्ष्मीः सुविरोरुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारणनिलयो धाता पुष्पः सः प्रजागरः ऊर्ध्वगः सप्तथाचारः प्रणदः प्रणवः पणः प्रमाणं प्रणल्यः प्रणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तुरस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिरज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञवृद्ध्यग्निगृध्यग्नि यज्ञभुग्यज्ञसाधनः यज्ञान्तकृध्यग्निगुह्यमन्नमन्नादेव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नन्दनः स्रष्टा क्षितीयः पापनाशनः शङ्खाभृन्नन्दकी चक्री शाङ्गधन्वगदाधरः अर्थाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः कृष्णार्पणमस्तु कृष्णार्पणमस्तु कृष्णार्पणमस्तु।